नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य 29 कथायाः विषये आलोचनां करिष्यामः। एतस्याः 29 कथायाः शीर्षकस्य नाम भवति संस्कृति विकृतिश्च। तर्हि आयान्तु विषयारम्भं कुर्मः। महमदीय शासकानाम् उत्तराधिकारी कः भविष्यति इत्यस्मिन् विषये कुत्रापि कोऽपि नियमः नास्ति। नियमाभावात् बलशालिनः दुर्बलानाम् उपरि अत्याचारमकुर्वन् औरंगजेबः स्वभ्रातॄन् हननं कृत्वा पीतरं शाहजहानं कारागारे निक्षिप्य राजा अभवत्। बंदी दुखी पिता शाहजहां पुत्रं औरंगजेबम् अवदत्, अहं केवलं काश्चन शिशून् अत्र पाठयिष्यामि, कृपया मह्यम् अनुमतिं प्रददातु इति। औरंगजेबः कुपितः सन्नुवाच, अरे वृद्ध, शासनस्य लालसा त्वयि एतावतापि विद्यते। त्वं किं चिन्तयसि? प्रजाः न भवन्ति चेत् शिशुं शासिष्यसि। पुत्रतः एतादृशमशोभनीयं वचनं निशम्य शाहजहां इत्यस्य मुखात् कतिचन शब्दाः निःसृताः जाताः। तदनु शाहजहां अवोचत्, हिन्दुसन्ततिः अतीव पितृभक्ति पूर्णा भवति। मात्रे पृथिव्याः अपेक्षया उच्चस्थानं पित्रे स्वर्गापेक्षया उच्चस्थानं प्रददति। यदि त्वं द्रष्टुमिच्छसि श्रवणकुमारं पश्य। हिंदूनां धर्मग्रंथं पठ पश्य। तत्रोल्लिखितमस्ति यथा जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। किन्तु अस्माकं दौर्भाग्यं यद् वयं संस्कृतिः परंपराः महिमानं च विस्मरामः। अद्य वयं पश्यामः यत् एका माता पंचपुत्रान् पालयितुं समर्था भवति, किन्तु अद्य पंचपुत्राः एकां मातरं पालयितुं नैव समर्थाः भवन्ति। वेदे ऋषिगणाः प्राकटयन्, यदा वयं संस्कृति परंपरया प्रेरिताः भवेम, तदा वयं जीवनस्य शैलीं विस्मराम। तदा केवलमस्मासु हाहाकार एव वर्तते
इति शिक्षा मातापित्रोः सेवा कर्तव्या परंपरा न विस्मर्तव्या अद्य एतावत् पर्यन्तं वयं 29 कथायाः विषये आलोचनां कृतवन्तः। श्वः 30 कथायाः विषये आलोचनां विधास्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।